अस्याम कक्षायाम ये संयुक्ता छात्रा सन्ति येषां समेषां कृते पूर्वं तु अद्यतनीनायां कक्षायाम् अहं स्वागतं व्याहरामि। मूकं करोति वाचालं पंगुं लंघयते गिरिं यत् कृपा तमहं वंदे परमानंद माधवम्। प्रियांशः छात्राः भवद्भिः पूर्वस्मिन् पूर्वेषु कालेषु कालांशेषु वा षड् श्लोकाः पठिताः। अद्य वयं पञ्च श्लोकाः पठिताः। अद्य वयं षष्ठ श्लोकं पठिष्यामः। पूर्वं तु भवद्भिः ज्ञातं यत् पञ्चमश्लोकात् नवमश्लोकपर्यन्तं महाकविकालिदासः किं करोति, रघुकुले समागतानां रघुकुले ये प्रसिद्धाः राजानः सन्ति तेषां राज्यामेव वर्णनं विदधाति महाकवि कालिदासः, कविता वनिता विलासः कवि कालिदासः। कवि कालिदासस्य वैशिष्ट्यम् इदानीं भवन्तः सर्वे शैल्या माध्यमेन तेषां कीदृशी शैली वर्तते, सा शैली वस्तुतः दुर्लभा एव। ऐसा शैली भवद्भिः द्वित्रेषु कविषु एव लभ्यते, परन्तु कवि कालिदासस्य इयं शैली अतीव मनोरमा, अतीव सुन्दरा, अतीव आकर्षक, अतीव मनसि चेतांसि वा रमयति इयं शैली। पश्यन्तु इदानीं वर्णनं करोति पुनश्च, अहम् एषां राज्यां वर्णनं करोमि, वस्तुतः ते राजानः कीदृशाः सन्ति, अस्मद्वर्ण्याः सन्ति न वा, एवमेव अहम् इदानीं वदामि। नास्ति एतदभिप्रायः, भवन्तः सर्वे साक्षात् द्रष्टुं शक्नुवन्ति यत् येषां राज्यां वर्णनम् अहं करोमि ते राजानः कीदृशाः सन्ति। राज्यां वर्णनेनैव अस्माभिः नैव एवं नैव शक्यते यत् एवं नैव चिन्तितुं शक्यते यत् केवलम् अहमेव अरण्यरोदनं करोमि। अरण्ये रोदनं कीदृशं भवति? यदि कश्चित् जनः अरण्ये रोदिति तर्हि अरण्ये कश्चित् अपरः न भवति, अतः तस्य रोदनस्य नास्ति कश्चन लाभः। एतदर्थं वाल्मीकियादिकविभिः यद् वर्णितं तद् वस्तुतः उक्तं, यद्विषयः उक्तः वस्तुतः पाठकानां कृते तद्विषयः भुक्तः, यदुक्तः तद्भुक्तः। परन्तु भुक्तविषयः पुनः उच्यते चेत् तर्हि पुनरुक्तिदोषः, अतः पुनरुक्तिदोषापहरणाय पुनः तेषां राज्यां कीदृशं चरितं वर्तते, कीदृशम् आदर्शचरितं वर्तते, पुनश्च समाजस्य लाभः आदर्श स्वरूपं कीदृशं विधिहूतानां यथा कामार्चितार्थिनां यथा पराधदण्डानां
यथा काल प्रबोधिनाम। पुनश्च पश्यन्तु यथा विधिहुताग्नीनां यथा कामार्चितार्थिनां यथा पराददण्डानां यथा इष्टः श्लोकः अन्ते अहम् एतस्य अभिप्रायं वदिष्यामि। वस्तुतः अस्मत् कृते समाजस्य कृते एवम् आधुनिक विद्यार्थिनां च कृते ये वस्तुतः स्वदैनिकचर्यायाम् अतीव शिथिलाः सन्ति, अतीव विलम्बेन दैनिककृत्यानि समाचरन्ति, प्रातःकालात् शयनपर्यन्तं यानि यानि कृत्यानि आधुनिकविद्यार्थिभिः क्रियन्ते वस्तुतः तेषामुपरि किञ्चित् दिग्दर्शनं कृतं कविकालिदासेन। पुनश्च पश्यन्तु अत्र पूर्वम् उक्तमासीत् यत् श्लोके यानि सन्धियुक्तानि पदानि सन्ति सन्धियुक्तानि पदानि अस्माभिः पूर्वं चेतव्यानि। पुनश्च विच्छेदः विधेयः पदविच्छेदः विधेयः तदनुगुणमेव अस्माभिः अन्वयः करिष्यते। पश्यन्तु यथा विधिहूतानीनाम् अत्र नास्ति सन्धि, नास्ति अत्र स्वतंत्र पदानां या स्वतंत्र पदयोः नास्ति सन्धिः। अत्र सन्धि तु वर्तते आकाशवर्णे दीर्घादि सूत्रेण दीर्घसन्धि तु वर्तते। कुत्र? यथा विधि हुत अग्नीनां, यथा विधि हुत अग्नीनाम् अत्र सन्धि यः वर्तते सः सन्धिस्तु समस्त पदे एव अस्ति, न तु स्वतन्त्रयोः पदयोः वर्तते। यत् स्वतन्त्राणां पदानाम् इदानीं सन्धि भवद्भिः द्रष्टुं शक्यते, अपि तु स्वतन्त्ररूपेण अत्र सन्धेः दर्शनं नास्ति। काले तेषां या तयोः पदयोः तत्र सन्धि वर्तते, तयोः पदयोः वा तेषां पदानां पृथक् कृत्वा एव न लेख्यं भवति। श्लोके कदापि ये स्वतन्त्राणि पदानि आगच्छन्ति स्वतन्त्राणि पदानि एव अस्मै तत्र सन्धि वर्तते, अतः तत्र एव पदच्छेदः अस्माभिः समाचरणीयः। नो चेत् यदि समासे सन्धि वर्तते तत्र पूर्वं विग्रहः विधेयः, विग्रहस्य अनन्तरमेव पुनश्च सन्धिविच्छेदः भवति। अतः किं करणीयं? तत्र समस्तपदे सन्धिविच्छेदः पदविच्छेदः अस्माभिः नैव कर्तव्यः अन्वयकाले इति अहम् इच्छामि। अत्र सन्धि अस्ति आकाशवर्णे वेद हुत अग्नीनां हुत अत्र द्वयोः सम्यक् तत्र चिन्तयन्तु तदनुगुणमेव पदविच्छेदः करणीयः। अपरं पदं वर्तते यथा कामार्चितार्थिनाम्, अत्रापि स्वर्णदीर्घसन्धिः वर्तते परन्तु समासे अस्ति। यथा काम
अरचित अर्थीनाम यथा काम पुनश्च अर्चित पुनश्च अर्थीनाम। अत्र पदे पदद्वये एव संधि वर्तते। कुत्र कुत्र यथा काम पुनश्च अर्थीनाम इति अत्र वीडियो ऑफ वीडियो ऑफ करके बताएंगे तो शायद ज्यादा सुनाई आएगी। आज थोड़ा नेट आपका कमजोर है। बिल्कुल भी नहीं आ रही है, बहुत ज्यादा ही कट हो रही है। वीडियो ऑफ करने के बाद भी वही सेम प्रॉब्लम है। ध्वनि न आगच्छति या चित्रम न आगच्छति किम न इदानीं समस्यां वदतु। ध्वनि न आगच्छति, ध्वनि ही ध्वनि बहु हरि ओम।
ध्वनि नागच्छति। हाँ इदानीं है हाँ हरि ओम, हरि ओम, सर आवाज आ रहा है, अब आ रहा है। अब आवाज आ रही है। यस सर। अच्छा, ठीक है, प्रारंभ करते हैं। तो अन्वयम कुर्मः। अत्र पश्यन्तु सर्वाणि एव पदानि षष्ठी विभक्तौ बहुवचने सन्ति। पूर्वम् अपि अस्माभिः षष्ठीयुक्तपदानि दृष्टानि, अतः अत्र यानि युक्तपदानि सन्ति तानि षष्ठीयुक्तपदानि केवलं केवलमेव रघूणाम् इति पदस्य विशेषणानि सन्ति। अतः अस्मिन् श्लोके रघूणाम् इति पदं नैव उल्लिखितम्। रघूणाम् इति पदस्य उल्लेखः नैव कृतः। अब इदानीम् अस्मिन् श्लोके क्रियापि नास्ति, कर्तापि नास्ति, केवलं षष्ठीयुक्तपदानाम् उल्लेखः वर्तते। अतः करणीयं किम्? यदि एतादृशी स्थिति आगच्छेति श्लोके तर्हि किं करणीयम्? तत्र करणीयं यत् पूर्वन्तनं श्लोकं पश्यन्तु, पुनश्च अपरं श्लोकं, तस्य श्लोकस्य अग्रे यद् श्लोकमस्ति तत्र पश्यन्तु। यदा भवन्तः सर्वे यदा पश्यन्ति तदा एव विषयः स्वयमेव स्पष्टीभूतः भवति। अहं तु पूर्वस्मिन् श्लोके उक्तवान् आसम् यद् पूर्वस्मिन् श्लोके क्रिया नासीत् तस्य क्रियायाः पुनश्च कर्मणः स्वरूपं कुत्र लभ्यते, कुत्र लब्धमासीत्? तत्र नवमे श्लोके लब्धमासीत्। अतः और पुनश्च किमासीत्? कर्तुः स्वरूपं नैव, कर्तुः स्वरूपं तु पञ्चमे श्लोके आसीत्। अब इदानीं पञ्चमे श्लोके कर्तुः स्वरूपं, नवमे श्लोके क्रिया कर्मणस्य स्वरूपम् अस्माभिः लब्धम्। अव इत्यनयोः यानी पञ्चमनवमयोः श्लोकयोः मध्ये ये श्लोकाः समागच्छन्ति तेषां श्लोकानां मध्ये कर्तुः वा क्रियायाः स्वरूपं नैव स्पष्टम् उक्तमस्ति। अतः यदा वयम् अन्वयं कुर्मः तस्मिन् काले वयं पञ्चमश्लोकात् कर्तुः स्वरूपं, नवमश्लोकात् कर्मणः क्रियायाश्च स्वरूपम् अस्माभिः अत्र नीत्वा अत्र स्थापयिष्यते। पश्यन्तु यथा विधिहुताग्नीनां, यथा कामार्थितार्थिनां, यथा पर्रादण्डानां, यथा कालप्रबोधिनाम्। अद्य पुनश्च प्रारम्भे किम् अहमिति पदम् आनीयम्। अहं कः? कालिदासः। पुनश्च कर्म किं वर्तते? अन्वयम्। अन्वयस्य आशयः कः? वंशः। अन्वयं वक्षे, अहम् अन्वयं वक्षे, केषाम् अन्वयं वक्षे? अहं रघूणाम्
अन्वयम् बक्षे रघु कथम भूतानाम रघुणाम वर्णनम अहम बक्षे अहम कथम भूतानाम रघुणाम अन्वयम् बक्षे तदर्थमेव उक्तानि अत्र चत्वारि पदानि एतानि चत्वारि पदानि एव रघुणाम इति पदस्य विशेषणानि सन्ति। अत्र रघु यत् पदं रघुणाम इति पद इति पदम् इत्यस्मिन् पदे षष्ठी बहुवचनं वर्तते। अतः पश्यन्तु यथा विधिहूताग्नीनाम् अत्र इदं पदमपि षष्ठी विभक्तौ वर्तते, बहुवचने अस्ति। पुनश्च यथा कामार्चितार्थिनाम् इति पदमपि षष्ठी बहुवचने वर्तते। यथापराधदण्डानाम् इति पदमपि तत्र षष्ठी बहुवचने अस्ति। पुनश्च यथा कालप्रबोधिनाम् इति पदमपि षष्ठी बहुवचने अस्ति। अतः एतानि सर्वाणि एव चत्वारि पदानि केषां विशेषणानि? रघूणामिति विशेषणानि सन्ति। यदि भवन्तः सर्वे पूर्वन्तनं श्लोकम् अतीव सम्यक्तया पठितवन्तः, भवन्तः सर्वे यदि पठितवन्तः निश्चयेनैव एतस्य आशयः अतीव सारल्येन समागमिष्यति। केवलम् अत्र कर्तुः अपि उल्लेखः नास्ति, क्रियायाः कर्मणश्च उल्लेखः नास्ति। तर्हि किं करणीयम्? पञ्चमश्लोकात् कर्तुः, नवमश्लोकात् कर्मणः, कर्मणः पुनश्च कर्मणः यद् विशेषणम् अस्ति तद् और क्रियायाश्च स्वरूपं नीत्वा यदा वयम् अत्र आनयामः तदनन्तरमेव अस्य श्लोकस्य अन्वयः अस्माभिः सरलतया कर्तुम् अन्वयं सरलतया कर्तुं समर्थाः वयं भविष्यामः। पश्यन्तु अद्य अस्य श्लोकस्य कीदृश कथं भूतान्वयः भविष्यति। पश्यन्तु अहं पञ्चमश्लोकात् अहं कालिदासः, अहं कालिदासः यथा विधिहूताग्नीनां, पुनश्च यानि पदानि आगच्छन्ति अस्मिन् श्लोके तेषां पदानां यथावत् न्यासं कुर्वन्तु। यथा विधिहूताग्नीनां, यथा कामार्चितार्थिनां, यथा अपराधदण्डानां, यथा कालप्रबोधिनां, रघूणाम् अन्वयं वक्षे इति एतस्य श्लोकस्य अन्वयः भविष्यति। सम्यक् अवगतवन्तः न? अहं यथा विधिहूताग्नीनां, यथा कामार्चितार्थिनां, यथा अपराधदण्डानां, यथा कालप्रबोधिनाम् एवमेव प्रबोधिनां अन्वयं वक्षे इति रघूणाम् अन्वयं वक्षे इति आनयनं विधेयं। पुनश्च पञ्चमश्लोका अहमिति पदस्य आनयनं तदा एव अन्वयः सम्भविष्यति। नो चेत् तेषां पदानाम् आनयनम् अविधाय एव नैव कर्तव्यं भवितुं शक्नोति एतत् श्लोकस्य अन्वयः। अतः अन्वयः स्पष्टः सञ्जातः। इदानीं समस्तपदस्य कानि कानि समस्तपदानि सन्ति तेषां चयनम् अस्माभिः विधेयम्। अतः चत्वारि अस्मिन् श्लोके चत्वारि एव सन्ति, तेषु एव पदेषु समासः वर्तते। इदानीं अत्र समासः एवम् अत्र कुत्र समासः और कथं भूतः अस्ति, कुत्र समासः अस्ति इति अस्माभिः ज्ञातम्। परन्तु कथं भूतः समासः अस्ति, कीदृशः समासः अस्ति इदानीं विग्रहं कृत्वा वयं ज्ञास्यामः।
यथा विधि यथा विधि पुनश्च अत्र यथा विधि इत्यनयोः पदयोः पूर्वं समासः है ना। यथा विधि इत्यनयोः पदयोः समासः विद्धिम अनतिक्रम्य इति यथा विधि। यथा विधि इत्यनयोः पदयोः कीदृशः समासः भवति? अव्ययीभाव समासः। अव्ययीभाव समासे किं भवति? अव्ययीभाव समासे प्रायेण पूर्वपद पदार्थ प्रधानो अव्ययीभावः इति वेदराजाचार्येण उक्तं लघु सिद्धांत कौमुद्याम्। किमुक्तं? प्रायेण पूर्वपद प्रधानो अव्ययीभावः। अत्र अव्ययीभाव समासः वर्तते यतोहि यथा इति अव्ययस्य समासः विधि इति संज्ञया सह संजातः। एतदर्थमेव अत्र किं संजातः? अव्ययीभाव समासः संजातः। तस्य विग्रहः भवति विधिम् अनतिक्रम्य। विधिम् अनतिक्रम्य इति यथा विधि। आशय यत्र विधेः अनतिक्रमणं न भवति यद् विधि वर्तते तत् विधिमेव यानि कार्याणि संपादनीयानि भवन्ति तानि कार्याणि भवन्ति विधि विध्यनुकूलं तानि विध्यनुकूलानि भवन्ति तदा एव भवति यथा विधि। अतः यथा विधि इत्यनयोः द्वयोः पदयोः समासः कः समासः? अव्ययीभाव समासः। अब इदानीं यथा इत्यनयोः ये पदानि आगच्छन्ति तैः सह समासः इतोपि वर्तते। अत्र यथाविधि संजातं हुताग्नीनां हुताग्नीनां हुतः अग्निः येन हुतः अग्निः येन इति हुताग्निः हुतः अग्निः तेषां हुताग्नीनाम् इत्याशयः वर्तते। सम्यक् संजातः। अत्र कीदृशः समासः? बहुव्रीहिः समासः। बहुव्रीहिः समासः वर्तते अत्र यतोहि रघुणाम् इति विशेष्यस्य इदं पदं विशेषणं वर्तते। विशेषणं तु सर्वदैव किं करोति? संज्ञायाः सर्वनाम्नस्य विशेषणं करोति, विशेषतां वदति, विशेषतां स्पष्टतया निगदति, तद् भवति विशेषणम्। अतः यथाविधि इत्यनयो अव्ययीभावसमासः हुताग्नीनां हुताग्नि हुताग्नीनाम् अत्र कः आशयः? हुतः अग्निहुताग्निः अत्र हुत अग्नि इत्यनयोः अकर्षवर्णे दीर्घः इति सूत्रेण दीर्घसन्धि यदा कृतः तदा हुत अग्निः इति संजातः हुताग्निः इति संजातः। यदा हुताग्निः इति संजातः तदा एव किं करणीयम्? अत्र रघूणाम् इति षष्ठी षष्ठी विभक्तौ क्रियते मूले या विभक्ति स्वरूप प्रयोग कर्तव्य
बहुव्रीहि समासे यत्र कुत्रापि भवतु तत्र एवमेव कर्तव्यमस्ति यथा पश्यन्तु हुताग्निः होता एन इसके द्वारा आदि को अज्ञ जिस द्वारा वो लाना पड़ेगा इन अग्नि ही विधि होता अग्नि ही तेसाम यथा विधि होता ना प्रातिपदिकम किमस्ति एतस्य पदस्य यथा विधि होता अजंत इकारांत पुल्लिंग शब्द रूपाणि कथं चलन्ति कवि वत चलन्ति रूपाणि कवि कवि कवयः यथा विधि हुताग्नि विधिहूताग्निम् यथा विधिहूताग्निः एवमेव रूपाणि चलन्ति तद् षष्ठी विभक्तौ रूपं भविष्यति पुनश्च यथा काम यथा पश्यतु अतीव विशिष्ट दृश्यते अमार्थिनाम यत्तमति तार इत्यत्र अपि समासाय अस्माभिः दृष्टुं शक्यते अत्रादि समासः अस्माभिः दृष्टुं शक्यते यथा पश्यन्तु कामं अनतिक्रम्य यथा विधिम अनतिक्रम्य इति कामं अनतिक्रम्य अर्थात यत्र यत्र कामना क्रियते परंतु अहम कामनां करोमि परंतु मम कामनायाः कश्चित् अतिक्रमणं न करोति और कानि कार्याणि एव संपादनीयानि भवन्ति तदर्थं तदाशयमेव पदस्य तदाशयः एव अस्य पदस्य अतः यथा काम इत्यत्र पुनस्मम् अभिभावसम् आशा एव काम यथा काम इत्यनयोः पदयोः समासः कः समासः अभिभावसमासः विग्रह कीदृशः भविष्यति कामम् अनतिक्रम्य इति यथा काम अन्यत्र वयं पश्यामः नाम अर्थम् अत्र वयं पश्यामः अर्चितः अर्थी इति अर्चितार्थी अर्थी तेषाम् अर्चितार्थिनाम् तो यथा विधि अर्चितार्थिनाम् इत्यनयोः सहसुपाति सूत्रेण तत्र संज्ञयोः एव समासः संजातः यथा विधि हुताग्निनाम् इत्यनयोः यथा विधि और हुताग्निनाम् इत्यनयोः पदयोः समासः
समाशा यथा विधि हुताग्निनाम इत्यनेन सहशुपादि सूत्रेण प्रसंज्ञा संज्ञयोः समासः भविष्यति भवति सर्वमाहत्य बहुव्रीहि समासः तथा एव यथा कामार्थितादीनाम् अत्र यथा काम काम यथा इत्यनयोः अव्ययीभाव समासः और अर्चिता अर्चितः अर्थी अर्चितादि अर्थी तेषाम् अर्चितार्थिनाम् एवम् आशयः वर्तते अत्रापि बहुव्रीहि समासः वर्तते बहुव्रीहि समासः अस्ति यथा काम और अत्र पश्यन्तु अत्र प्रातिकं किम् एतस्य यथा कामार्थितार्थिनाम् एतस्य प्रातिपदिकं किम् नकारान्त हलन्त नकारान्त पुल्लिङ्ग शब्दः हलन्त यत् करिण् शब्दः भवति करि करिणौ करिणः करिणं करिणौ यथा यथा चलन्ति कामार्थितार्थी यथा कामार्थिनौ यथा विद्यार्थी भवति विद्यार्थिन् विद्यार्थिनः रूपाणि कथं चलन्ति विद्यार्थिन् यथा कामार्थितार्थी ठीक यथा कामार्थितार्थिनौ यथा कामार्थितार्थिनः अस्तु स्पष्टः स्पष्टतया अहम् उक्तवान् समासः का समासः पूर्वम् अस्माभिः अवधेयं समासः क्लिष्टविषयः भवति अथवा यथा कामात् कामम् अनतिक्रम्य अकामम् अनतिक्रम्य यथा काम अर्चितः अर्थी येन सः यथा कामितार्थेषां यथा कामितार्थिनां यथा कामार्चितार्थिनां प्रातिपदिकं किं यथा कामार्चितार्थिन् यथा कामार्चितार्थिन् यथा विद्यार्थिनः यथा रूपाणि तथा एव रूपाणि पश्यन्ति यथा कामार्थितार्थी यथा कामार्थिनौ यथा कामार्थितार्थिनः यथा कामार्थितार्थं यथा कामार्थितार्थिनौ यथा कामार्थितार्थिनः यथा कामार्थितार्थिना कामार्थितार्थिता यथा कामार्थितार्थिभ्यां यथा कामार्थिभिः एवं विभक्तो कामार्थितार्थिना इति रूपम् अत्र तत्र प्रातिपदिकं किं पुनः मूल तु बहुव्रीहि समासः परन्तु अपराधम् अनतिक्रम्य इति यथा अपराधम् इति यथा इति यथा
यथा यथापराध साम यथापराध अयम अस्ति अपराध दंड यथापराध दंडो यथापराध दंड यथापराध दंडम यथापराध दंडान दंडा दंड वर्तते अपराधम दंड दंड अपराधम अपराध उक्तम् बोधिनां कालम् अनतिक्रम्य इति यथाकाल कालम् अनतिक्रम्य इति यथाकाल अत्यत्रापि विभाव समासः पुनश्च यथाकाल प्रबोधिनां प्रबोधि प्रबोधः जागरणम् प्रबोधः जागरणम् सम्यक्। और ये प्रबोधी भवति यः जागरणम् अस्ति यस्य इति प्रबोधि प्रबोधास्ति अस्य इति प्रबोधि येषाम् अर्थात् यदा काल अनतिक्रम्य इति यथा उद्घाटन अत्र नास्ति बहुव्रीहिसमासः अत्र प्रबोधि शब्दः वर्तते प्रबोधि शब्दस्य अर्थः भवति जागरणकर्ता यः स्वयं जागृतः भवति सः प्रबोधि प्रबोधि शब्दः प्रबोधि और इत्यनयोः पदयोः समासः सञ्जातः अपराध यथाकालं प्रबोधि इत्यनयोः पदयोः समासः सह सुपा इति सूत्रेण सञ्जातः न सह सुपा इत्यनेन सूत्रेण सञ्जातः अत्र सह सुपा केवलसमासे भवति सुबन्धस्य सुबन्धेन सह समासः यत्र सञ्जायते तत्र भवति केवलसमासः तत्र सह सुपा इति सूत्रेण समासः सम्पाद्यते अतः यथा कालं कालम् अनधिक्रम् यथाकालबोधि हलन्त नकारान्त पुल्लिङ्ग शब्दः वर्तते यथाकालप्रबोधिन् कस्य रूपं विद्यार्थी विद्यार्थी यथा एव यथा अतः एतस्य इत्यत्र अत्र केवलसमासः कृतः
पश्यन्तु समासा भवद्भिः अवगतः चतुर्षु एव समासेषु बहुव्रीहिः समासः केवलः समासः वा अस्माभिः अवगतः अत्र केषां केषां पदानां कः प्रत्ययः षष्ठी शेषे अरे संबंध संबंध कारकम अस्ति संबंध कारकम अत्र यानि यानि पदानि आगतानि सन्ति तानि सर्वाणि एव पदानि रघूणाम इति पदस्य विशेषणानि सन्ति आगतानां समेषां पदानां स्थितिः षष्ठी विभक्ति षष्ठी भवति अतः अत्र अस्माभिः सन्धिपदः सन्धिपदं दृष्टम् अत्र अस्माभिः समस्तपदं दृष्टं पुनश्च अत्र येषां पदानां स्थितिः वर्तते तेषां पदानां स्थितिः अस्माभिः दृष्टम् एवं कारकं सम्बन्धे अत्र सम्बन्धकारकम् अस्ति तस्य सम्बन्धः केन सह अस्ति रघूणां सह अस्ति इति अस्माभिः अत्र दृष्टम् अत्र कीदृशाभावः कविकालिदासः निगदति यत् अहं कालिदासः रघूणां तो रघूणां वंशस्य वर्णनं करोमि वंशं कथयामि कुलं विवर्णामि विवर्णयामि तर्हि रघूणां कियान् प्रभावः वर्तते रघुप्रियाः राजानः सन्ति इति प्रथम इति षष्ठे श्लोके प्रथमपदे अतीव स्पष्टतया निगदितं कालिदासेन यथा यथा विधिहुताग्निना रघूणाम् अत्र व्याख्या अस्माभिः विधेया व्याख्या अर्थभावार्थं तु अहम् इतः परं वदामि पुनश्च व्याख्यां व्याख्या अस्माभिः विधेया व्याख्याया व्याख्याशैली अस्माभिः पूर्वमुक्तमासीत् उक्ता आसीत् कथं यथा विधि यथा पर्यायः कः पूर्वक यथा विधि पूर्वक सविधि न हुताग्नीनाम् अभूत है यत होमयज्ञानाम् सविधि कृत होम यज्ञानां हुत यज्ञानां हुतादीनां कृत होम यज्ञानां या कृत यज्ञानां सविधि कृत यज्ञानां अस्माभिः यद् व्याख्या विधेया तथा एव अत्र यस्य व्याख्या अस्माभिः यस्य पदस्य व्याख्या अस्माभिः क्रियते तस्मिन् पदे षष्ठी विभक्ति बहुवचनं तथा एव यथा अस्माभिः अन्यत् पदम् अत्र व्याख्यारूपेण आनीयते तस्मिन्नपि षष्ठी षष्ठी विभक्तेः बहुवचनस्य दिग्दर्शनं करिष्यते यदा तदा एव व्याख्या भविष्यति अत्र पश्यन्तु यथा विधि उताग्निनां सविधि कृतहोमयज्ञानाम् इति व्याख्या पुनश्च यथा कामार्जितार्थिनां यथा काम है ना कामना अभिलाषपूर्वकम् अत्र कामना यथा भल कामना काम अभिलाष तत्कृत याचिकानां तत्कृत अभिलाष सत्कृत याचिकानाम् इत्यादि यथा पाददण्डान्
अपराधानुकूल दात्री नाम दंडानुकूल वो अपराधानुकूल अधिकारी नाम यथाकाल कालानुकूल समयानुकूल जागरण कर्ताम जागरण जागृतानाम इतिहास यथा काल प्रबोधिनाम इत्यस्य आशय यथा काल समयानुकूल समयानुकूल जागरण जागरण शीलानाम रघुणाम अन्वयम अहम इदानीम विवरणयामि कथयामि वदामि इति व्याख्या भवति सरलार्थः कः इति अस्माभिः अत्र अवधेयः अवधेयम् कालिदास कथयति रघूणाम अन्वयमहं वदामि रघूणाम अन्वये कीदृशाः राजानः सन्ति सः कथयति रघुकुले ये राजानः सन्ति विध्यनुकूलं विधिपूर्वकं यज्ञं कुर्वन्ति विधि अनुकूलं यज्ञं कुर्वन्ति अर्थात सर्वेषां प्राणिनाम् एतदपि कर्तव्यं वर्तते ते सर्वे यज्ञं कुर्युः यथा रघुकुलस्य राजानः सन्ति तेऽपि यज्ञं कुर्वन् अतः तेषां विशिष्टचरितेषु एतत् चरितम् अपि वर्तते यत् ते विध्यनुकूलं यज्ञस्य यः विधिः वर्तते तस्य विधेः अनुकूलमेव ते राजानः यज्ञं कुर्वन्ति स्म विधिम् अनतिक्रम्य विधिम् अतिक्रम्य ते यज्ञं न कुर्वन्ति स्म ते यः विधिः वर्तते यज्ञस्य तद् विधिं स्वीकृत्य एव ते सर्वे यज्ञं कुर्वन्ति स्म इत्याशयः प्रतिदिनं यथा विधि यज्ञं कुर्वन्ति स्म इति प्रथमं वैशिष्ट्यं वर्तते रघूणां वंशस्य ये राजानः प्रचलिताः सन्ति यथा कामार्जितार्थिनाम् अर्थात् तेषां चरितं भवति स्म यत् द्वारे ये आगताः भवन्ति याचकाः ये यद् किमपि वाञ्छन्ति स्म ये यदपि याचन्ते स्म तदनुगुणम् एव ते राजानः ददति स्म किमपि इहां कृतवा याचकाः तदनुगुणमेव तेषाम् इच्छा पूर्तिं कुर्वन्ति स्म यतोहि याचिकः किमपि याचितवान् परन्तु तद्गुणम् एव अहं न दातुं शक्नोमि इति आशयः न भवति स्म रघूणां राणां हृदये याचिकः यत् किमपि सः वाञ्छति सः राजानः किं कुर्वन्ति स्म राजानः तत्सर्वं ददाति स्म यत् वाञ्छन्ति स्म याचकाः तदनुगुणमेव ते राजानः ददति स्म इत्याशयः यथा कामार्जितार्थिनाम् पुनश्च यथापराधदण्डानां तेषाम् एकम् इतोपि चरितं वैशिष्ट्यम् आसीत् यत् रघूणां ये राजा रघुकुले ये राजानः आसन् तेषां राज्ये यः कश्चित् अपि अपराधी अपराधं करोति स्म तेषां कृते अपराधस्य दण्डविधानं
केवलम अपराध दृष्टि पथे कृत्वा एव भवते स्म। यदि अर्थात अपराधानुगुणं तेषां दंड विधानम आसीत्, यतो हि कश्चित् सामान्य स्त्रियं कृतवान्, परंतु तस्य कृते किम् मृत्युदंडं न भवति स्म। कश्चित् सामान्य हिंसा कृतवान्, सामान्यतया किमपि दोषं कृतवान्, तर्हि तस्य कृते सामान्यैव दंडं, सामान्य दंड विधानम आसीत्। यः किमपि विशिष्टं अपराधं कृतवान् तस्य कृते अपराधस्य कृते विशिष्ट दंडम आसीत्। एवम् आसीत् तस्य तेषां रघुकुले समागतानां राज्ञाम् एतद् वैशिष्ट्ययुक्तं चरितम्। यथा काल प्रबोधिनां अर्थात् समयानुगुणं, यथा ब्रह्म मुहूर्ते उत्तिष्ठेत कामार्थौ चानुचिन्तेत इति मनुस्मृतिनापि उक्तम्, इति मनुस्मृतौ अपि उक्तम्। अर्थात् ब्रह्म मुहूर्ते न अत्र तेपि राजानः किम् ब्रह्म मुहूर्ते उत्तिष्ठन्ति स्म, ब्रह्म मुहूर्ते उत्तिष्ठन्ति स्म, अथवा न एव सप्तवादन पर्यन्तं, न अष्टवादन पर्यन्तं तत्र शयनं कापनश्च यत् कार्यमस्ति तत्र शय्यायाः उत्थाय पुनः शीघ्रं शीघ्रम् एवं कृत्वा सर्वं तत्र सम्पूर्ण एव दिनचर्या किं दिनस्य अवस्था भवति। अतः समयेन यः उत्तिष्ठति, समयेन यः जागर्ति, तस्य जीवने अतीव समृद्धिः आगच्छति, तस्य जीवने सहिष्णुता आगच्छति, तस्य जीवने धनधान्यस्य स्थितिः अतीव भवति। परन्तु समयेन यः न जागर्ति, समयेन यः न उत्तिष्ठति, शय्यायाः त्यागं न करोति, तदा तस्य जीवने समृद्धिः नैव आगन्तुं शक्नोति। यथा कविना एकेन कविना उक्तम् है ना, सूर्योदये सूर्यास्तमिते शयानं यदि चक्रपाणि, अर्थात् सूर्योदयस्य पश्चात् अपि यः शयनं करोति एवं लक्ष्मी तस्य पार्श्वे नैव स्थातुं शक्नोति। इत्यस्य अतीव प्रासङ्गिकता वर्तते अस्मिन् समये। अस्मिन् समये जनाः रात्रिकाल आरात्रि कार्यं कुर्वन्ति, रात्रिपर्यन्तं विलम्बयन्ति, प्रातः दशवादनम् एकादशवादन पर्यन्तं स्वपन्ति। परन्तु कार्यं सामान्यरूपेण अस्माभिः ब्रह्म मुहूर्ते उत्थाति यथा अस्मिन् श्लोके जो है स्थितिः दृश्यते। एतस्य श्लोकस्य वयम् आशयं पुनश्च हिन्दीभाषायाम् अवगच्छामः। देखो गोकुल के तो उनमें
पाठकों के लिए, सामाजिकों के लिए और मेरे लिए कितना अनुकरणीय है उसका रहा। पहले श्लोक में देखिए, मैं का रघु के वंश को कहूंगा के कहूंगा कुल के राजाओं की स्थिति है कहते हैं विधि होती नाम, जो विधि के अनुकूल यज्ञ जो यज्ञ के धान के हमें गुरु जी आवाज बहुत ज्यादा ये करते। करते और दूसरा अपने द्वार पर आए हुए जो याचक हैं जिन्होंने कुछ याचना कर ली इच्छा के अनुसार देते वो जितनी याचना की जितना धन मांगा उतना धन दे दिया। ऐसे वो राजा थे यथापराध दंडा नाम, वे कभी भी अपराध के लिए छोटा दंड नहीं देते थे या छोटे दंड के लिए तो छोटे अपराध के लिए बड़ा दंड नहीं देते थे। उनकी प्रजा में जो व्यक्ति जिस मात्रा में जैस जिस प्रकार का दंड जिस प्रकार का अपराध करता था उस अपराध के अनुकूल ही उसे दंड देते थे। ये कितना बड़ा विधान है न्याय में। हमारी न्याय जो प्रक्रिया है भारतीय न्याय प्रक्रिया आज क्या हो रहा है उलट हो गया है। पहले तो अपराधियों को दंड नहीं, अपराधी दंडित नहीं होते। जिन अपराधियों को दंड मिलता है जिन अपराधियों को दंड मिलता है या तो अपराधी होते नहीं है, वो अपराधी नहीं होते वो निर्दोष होते हैं। दंड दिया जा रहा है और जो दंड विधान के योग्य हैं उन्हें स्वतंत्र कर करके उन्हें जो है स्वतंत्र कर दिया जाता है। तो आज की इस प्रक्रिया में इस शासन में यथापराध दंडा नाम का की जो प्रासंगिकता है बहुत बड़ी है कि जब हमारे दंड विधान में इस प्रकार का संशय हो जाएगा तो समाज में एक अप्रतिष्ठा फैल जाएगी, समाज में अव्यवस्था फैल जाएगी, आपस में असंतोष फैल जाएगा, लोग दुखी रहेंगे। तो उस समय रघुकुल के राजाओं में दंड विधान अपराध के अनुकूल था। ये नहीं होता था कि जिसने दंड अपराधी ने किया उसको दंड नहीं दिया जाता था, क्योंकि अगर अपराधी को दंड दिया जाएगा तो अपराधी दूसरे अपराधी भी सचेत होकर के वो गलत कार्य नहीं करेंगे। इसलिए ये दंड विधान का एक बहुत बड़ा महत्वपूर्ण स्थान होता है। लेकिन यदि वही अपराधी दंडित नहीं होता है तो अनेक क्रूर कृत्यों को करता हुआ आगे बढ़ता चला जाता है। जैसे कि जो अपराध की लाभ कारण है हमारे सरकार दंड विधान है वो अत्यंत शिथिल है। दंड विधान हमारे प्राचीन रघुकुल के जो राजा हैं उनमें बड़ा सशक्त था, इस कारण से उनकी प्रजा संयमित संतुलित और सुखी और समृद्ध युक्ति थी। लेकिन आज का जो दंड विधान है कितना विचित्र है सरकार का, किसी अपराधी को उसके मृत्यु पर्यंत तक भी दंड नहीं मिल पाता है। किसी ने बलात्कार कर दिया, किसी ने किसी की हत्या कर दी, उसका जो है केस न्यायालय में चलता रहता है, चलता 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 इतना लंबा हो जाता है कि वकील आदि जो न्याय के मूर्ति कहे जाते हैं, न्याय को आगे जनदान करने वाले होते हैं, चंद पैसों के कारण बिक जाते हैं और उस अपराध को इतना फैला देते हैं कि उस व्यक्ति को अपराध का दंड ही नहीं मिल पाता। तो आज की परिस्थिति में अगर यथापराध दंडा नाम को देखेंगे तो बहुत भयावह स्थिति हो रही है समाज की, जिस स्थिति के कारण आप पूरा समाज विश्रृंखलित हो रहा है, पद्दलित हो रहा है, सज्जनों का जीवन कष्ट में आ गया है, सामान्य जीवन अब क्या कर रहा है, अब जो है एक सुख और शांति के आश्रय की तलाश में है कि कौन सा ऐसा व्यक्ति बीच में आ जाए। सोच उससे तो बड़े लोगों का आज अपराध के दंड विधान की जो स्थिति समाज में दिखाई पड़ रही है वो बहुत ही चिंतनीय है और बहुत ही जो है वो सोचने योग्य है।
लेकिन प्राचीन राजाओं के जीवन ऐसा कुछ नहीं ऐसे नहीं था, बहुत अपराध अपराध करने और तो यथा काल प्रबोधिनाम, यथा काल ब्रह्म मुहूर्त में उड़ जाते थे, चिंतन करते थे, प्रजा में मिले हुए असंत या सुख के को हटाने के लिए विचार करते थे, उसकी समृद्धि और उसके विकास के लिए सतत लगे धर्म में लगे रहते, प्रजा को धर्म में लगाते थे। तो ब्रह्म मुहूर्त में उठना वास्तव में हमारे ज्ञान, हमारे बुद्धि को स्पष्ट करने, उसे और बढ़ाने का एक तौर तरीका होता है, एक अच्छा काल है, एक अच्छा समय माना जाता है, जिसमें हमारी हमारी अगर शुरुआत होती है कार्यों की तो वो सफलता की ओर जाती है। और प्रातः काल उठने में आयुर्वेद में तो इसका बहुत ही सुंदर वर्णन किया गया है। आयुर्वेद का एक ग्रंथ है चरक संहिता और सुश्रुत संहिता, इसके बाद प्राचीन जो आचार्य हैं वाग्भट ने अष्टांग हृदयम और अष्टांग संग्रह की रचना की। तो अगर आपको मौका मिले तो एक बार चरक संहिता देखिए, उसका सूत्र स्थान, जिस सूत्र स्थान में आयुर्वेद में किस प्रकार ब्रह्म मुहूर्त के उठने को साक्षात अमृत को प्राप्त करने के लिए संकेत किया गया है। और ये बात देखिए राजाओं में है, और देखो ये जागना एक बहुत बड़ी बात है, और जिसके जीवन में ये जागरण समय अनुकूल होता है वो उसका जीवन बहुत ही प्रशस्त और बहुत ही उत्कृष्ट होता है। इसलिए ये चार प्रकार की विशेषताएं उन रघुकुल के राजाओं में थी। एक तो उस समय से यज्ञ करते थे, विधि पूर्वक यज्ञ करते थे, और जो याचक होते थे उन्हें निराश नहीं उठाते थे, जो याचना करते थे जितनी चाहिए सामग्री चाहिए इतना धन चाहिए वो उसे देते थे, और जिस व्यक्ति ने जैसा अपराध किया है उस मात्रा उसके अपराध की मात्रानुकूल ही उन्हें दंड दिया जाता था, और वो समय से ब्रह्म मुहूर्त में जागरण करने वाले थे। इस प्रकार उत्कृष्ट राजाओं का चरित्र जो है इसमें वर्णित किया गया है, अलंकारों की स्पष्टता इसमें जो है नहीं है और रस की स्थिति भी नहीं दिखाई पड़ रही है, अनुष्टुप छंद जो है इसमें है। तो इस प्रकार का ये श्लोक आपके सामने मैंने रखा, आप इस श्लोक के रट लीजिए, इसको बहुत ध्यान से पढ़िए और इसको याद करिए, इसको अपने जीवन में चरितार्थ करिए, तब ये श्लोक, ये केवल श्लोक श्लोक नहीं है, ये जीवन की समग्रता है, जीवन को सुधार करने का एक साधन है, जीवन को स्वर्णमय बना एक जो कालिदास के द्वारा इसको दिया गया है और रघुकुल के चरित्र के विषय में बताया गया है। तो विद्यार्थियों आज की कक्षा बस यहीं तक, कल फिर पुनः हम इसी समय आपसे मिलेंगे एक नए के साथ, जिसमें कुछ नए गुण होंगे, नई बातें होंगे, नई सीख होगी, जीवन को नए पथ में ले जाने का एक मार्ग हमारे लिए प्रशस्त होगा। आइए आज की कक्षा का समापन करते हैं, इसके पहले 1 मिनट तक 1 मिनट आपसे बात कर लेते हैं, किसी के अंदर कोई प्रश्न हो पूछ सकता है। हरिओम हरिओम, प्रणाम गुरु जी। हेलो प्रणाम गुरु जी। हेलो हेलो। हाँ हाँ मैं आवाज सुन रहा हूँ। हाँ प्रणाम गुरु जी। गुरु जी ये पूछ रहे थे कि जैसे इसमें ये अविधा लक्षणा व्यंजना में कौन सब शक्ति। इसमें तो सीधा जो है ना वो यस।